शुकः पिकः मयूरः चटकः चटका मयूरः पिकः काकः कपोतः कुक्कुटः शेनः चटकः पिकः मयूरः अवगतम्? एते पक्षी पशूनां नामानि वदामः। वदन्तु सिंहः गधः धेनुः व्याघ्रः गजः अजः शुनकः श्वानः गन्धर्वः महिषः महिषी वृषभः गधः वृषभः गजः अजः धेनुः बिडालः काकः कीटः। इदानीं ताः पश्यामः। शशकः शूकरः पिकः शूकरः गन्धर्वः उष्ट्रः व्याघ्रः